अथ प्राधानिक रहस्य विनियोग। ओम अस्य श्री सप्तशती रहस्यत्रय नारायण ऋषिः अनुष्टुप् छन्दः श्री महाकाली महालक्ष्मी महासरस्वत्यो देवता यथोक्त फल प्राप्त्यर्थं जपे विनियोगः। राज्योवाच भगवन्वतारामे चण्डिकायास्त्वयोदिताः येषां प्रकृतिं ब्रह्मन् प्रधानं वक्तुमर्हसि आराध्ययं यन्मया देव्या स्वरूपं येन चाद्विज विधिना ब्रूहि सकलं यथावत् प्रणतस्य मे। ऋषिरुवाच इदं रहस्यं परम मनाख्येयं प्रचक्ष्यते भक्तोऽसीति न मे किञ्चित् तवावाच्यं नराधिपः। सर्वास्याद्या महालक्ष्मीस्त्रिगुणा परमेश्वरी लक्ष्यालक्ष्यस्वरूपा सा व्याप्य कृष्णं व्यवस्थिता। मातुलुङ्गं गदाखेटं पानपात्रं च बिभ्रति नागं लिङ्गं च योनिं च बिभ्रति नृपमूर्धनि। तप्त कांचन वर्णाभा तप्त कांचन भूषणा शून्यं तदखिलं स्वयं पूरयामास तेजसा। शून्यं तदखिलं लोकं विलोक्य परमेश्वरी बभार परमं रूपं तमसा केवलेन हि। सा भिन्नाञ्जन शङ्कास दृष्टाङ्कित वरानना विशाललोचना नारी बभूव तनुमध्यमा। खड्गपात्र शिराखेटैरलङ्कृत चतुर्भुजा कबन्धहारं शीर्ष बिभ्राणा हि शिरस्त्रजं। सा प्रोवाच महालक्ष्मीं तामसी प्रमदोत्तमा नाम कर्म च मे मातर्देहि तुभ्यं नमो नमः। तां प्रोवाच महालक्ष्मीस्तामसीं प्रमदोत्तमा ददामि तव नामानि यानि कर्माणि तानि ते। महामाया महाकाली महामारी क्षुधात्रिषा निद्रा तृष्णा चैकवीरा कालरात्रि दुरत्यया। इमानि तव नामानि प्रतिपाद्यानि कर्मभिः एभिः कर्माणि ते ज्ञात्वा योधीते सोऽश्रुते शुकम्। तामित्युक्त्वा महालक्ष्मीः स्वरूपमपरं नृप सत्वाख्येनातिशुद्धेन गुणेनेन्दुप्रभं दधौ। अक्षमालाङ्कुशधरा वीणा पुस्तकधारिणी सा बभूव वरा नारी नाम्नान्यस्यै च सा ददौ। महाविद्या महावाणी भारती वाक्सरस्वती आर्या ब्राह्मी कामधेनुर्वेदगर्भा चधीश्वरी। अथोवाच महालक्ष्मीर्महाकालीं सरस्वतीं दिवां जनयतां देव्यो मिथुनेष्वानुरूपतः। इत्युक्त्वा ते महालक्ष्मी ससर्ज मिथुनस्वयं हिरण्यगर्भौ रुचिरौ स्त्रीपुंसौ कमलासनौ। ब्रह्मन् विधे विरञ्चेति धातरित्याहतं नरं श्रीपद्मे कमले लक्ष्मीत्याह माता च तां प्रियम्। महाकाली भारती च मिथुने सृजता सह एतयोरपि रूपाणि नामानि च वदामि ते। नीलकण्ठं रक्तबाहुं श्वेताङ्गं चन्द्रशेखरं जनयामाश पुरुषं महाकाली सीतां त्रियं। दारुद्रः शङ्करस्थाणुः कपर्दी च त्रिलोचनः त्रयी विद्या कामधेनु शास्त्री भाषाक्षरास्वरा। सरस्वती श्रियं गौरीं कृष्णं च पुरुषं नृप जनयामास नामानि तयोरपि वदामि ते। विष्णु कृष्णो ऋषिकेशो वासुदेवो जनार्दनः उमा गौरी सती चण्डी सुन्दरी शुभगा शिवा। एवं युवतयः सद्यः पुरुषत्वं प्रपेदिरे चतुष्मन्तो-नुपश्यन्ति नेतरे तद्विदो जनाः। ब्राह्मणो प्रपदो पत्नीं महालक्ष्मीर्नृपत्रयीं रुद्राय गौरीं वरदां वासुदेवाय च श्रियम्। स्वरया सह सम्भूय विरञ्चोण्डमजीजनद
बिभेद भगवान् रुद्रस्तद्गौर्या सह वीर्यवान् अंडमध्ये प्रधानादि जात कार्यमभून् नृप महाभूतात्मकं सर्वं जगत् स्थावर जंगमम् उपोखपालयामास तल्लक्ष्म्या सह केशवः संजहार जगत् सर्वम् सह गौर्या महेश्वरः महालक्ष्मीर्महाराज सर्वसत्त्वमयीश्वरी निराकारा च साकार सैव नानाविधान् भृत् नामान्तरैर्निरूप्यैषा नाम्ना नान्येन केनचित् ॐ प्राधानिक रहस्यं सम्पूर्णम् अध वैकृतिकं रहस्यम् त्रिगुणा तामसी देवी सात्विकी च त्रिधोदिता सा सर्वा चंडिका दुर्गा भद्रा भगवतीर्यते योग निद्रा हरेर्रुक्ता महाकाली तमोगुणा मधुकैटभनाशार्थं यां दृष्ट्वा वाम्बुजासनः दशवक्त्रा दशभुजा दशपादाञ्जनप्रभा विशालया राजमाना त्रिंशलोचनमालया स्फुरत दशनद्रष्टा सा भीमरूपापि भूमिप रूपसौभाग्यकान्तीनां सा प्रतिष्ठा महाश्रयः खड्गबाणगदाशूल चक्रशङ्खभुशुण्डिभृत् परिघं कार्मुकं शीर्षं च्योद्रुधिरं दधौ एषा सा वैष्णवी माया महाकाली दुरत्यया आराधिता वशीकुर्यात् पूजा क्रतुश्चराचरं सर्वदेव शरीरेभ्यो याविर्भूतामितप्रभा त्रिगुणा सा महालक्ष्मी साक्षान् महिषमर्दिनी श्वेतानना नीलभुजा सुश्वेतस्तनमण्डला रक्तमध्या रक्तपादा नीलजग्नोरुन्मदा सुचित्र जगन्नाचित्र माल्याम्बर विभूषणा चित्रानुलेपना कांति रूप सौभाग्यशालिनी अष्टादश भुजा पूज्या सा सहस्र भुजा सती आयुधान्यत्र वक्ष्यन्ते दक्षिणाधा करक्रमात् अक्षमाला च कमलं वाणोषिः कुलशं गदा चक्रं त्रिशूलं परशुः शङ्खो घण्टा च पाशकः शक्तिर्दण्डश्च चर्मचापं पानपात्रं कमण्डलुः अलङ्कृतभुजामेभिरायुधैः कमलासनम् सर्वदेवमयीमीशां महालक्ष्मीमिमां नृप पूजयेत् सर्वलोकानां सदेवानां प्रभुर्भवेत् गौरी देहात् समुद्भूता सा सत्त्वैकगुणाश्रया साक्षात् सरस्वती प्रोक्ता शुम्भासुरनिवर्हिणी गदौ चाष्टभुजा बाण मुसले शूलचक्रभृद शङ्खं घण्टां लाङ्गलं च कार्मुकं वसुधाधिप एषा सम्पूजिता भक्त्या सर्वज्ञत्वं प्रयच्छति निशुम्भमथनी देवी शुम्भासुरनिवर्हिणी इत्युक्तानि स्वरूपाणि मूर्तीनां तव पार्थिव उपासनं जगन्मातुः पृथगाशां निशामय महालक्ष्मीर्यदा पूज्य महाकाली सरस्वती दक्षिणयोत्तरयोः पूज्य पृष्ठतो मिथुनत्रयम् विरञ्चिः स्वरया मध्ये रुद्रो गौर्या स दक्षिणे वामे लक्ष्म्या ऋषिकेशः पुरतो देवतात्रयम् अष्टादशभुजा मध्ये वामे चास्यादशानना दक्षिणेष्टभुजा लक्ष्मीर्महतीति समर्चयेत् अष्टादशभुजा चैषा यदा पूज्या नराधिप दशानना चाष्टभुजा दक्षिणयोत्तरयोस्तदा कालमृत्यु च सम्पूज्यो सर्वारिष्टप्रशान्तये यदा चाष्टभुजा पूज्या शुम्भासुरनिवर्हिणी नमास्या शक्तया पूज्यास्तदा रुद्रविनायकौ नमो देव्या इति स्तोत्रैर्महालक्ष्मीं समर्चयेत् अवतारत्रयार्चायां स्तोत्रमन्त्रास्तदास्त्रयाः अष्टादशभुजा चैषा पूज्या महिषमर्दिनी महालक्ष्मीर्महाकाली सैव प्रोक्ता सरस्वती ईश्वरी पापपुण्यानां सर्वलोकमहेश्वरी महिषान्तकरी येन
पूजिता सा जगत्प्रभुः पूजयेत् जगतां धात्रीं चण्डिकां भक्तवत्सलाम् अर्घ्यादिभिरलङ्कारैर्गन्धपुष्पैस्तथाक्षतैः धूपैर्दीपैश्च नैवेद्यैर्नानाभक्ष्यसमन्वितैः रुधिराक्तेन बलिना मांसेन शुरया नृप बलिमासादिपूज्येयं विप्रवर्या मयेरिता तेषां किल शुरामाशैर्नोक्ता पूजा नृप क्वचित् प्रणामाचमनीयेन चन्दनेन सुगन्धिना सकर्पूरैश्च ताम्बूलैर्भक्तिभावसमन्वितैः वामभागे ग्रतो देव्याश्चिन्नशीर्षं महासुरम् पूजयेन्महिषं येन प्राप्तं सायुज्यमीशया दक्षिणे पुरतः सिंहं समग्रं धर्ममीश्वरं वाहनं पूजयेद्देव्या धृतं येन चराचरं कुर्याच्च स्तवनं धीमास्तस्या एकाग्रमानसः ततः कृताञ्जलिर्भूत्वा स्तुत्वीतचरितैरिमैः एकेन वा मध्यमेन नेकैनेतरयोरिह चरितार्धं तु न जपेत् जपक्षिद्रमवाप्नुयात् प्रदक्षिणा नमस्कारान् कृत्वा मूर्ध्नि कृताञ्जलिः क्षमापयेत् जगद्धात्रीं मुहुर्मुहुर्तन्द्रितः प्रतिश्लोकं च जुह्यात् पायसं तिलशर्पिषा जुह्यात् स्तोत्रमन्त्रैर्वा चण्डिकायै शुभं हविः भूयो नाम पदैर्देवीं पूजयेत् सुषमाहितः प्रयतः प्राञ्जलिर्प्रहव प्रणम्यारोप्य चात्मनि सुचिरं भावयेत्तीशां चण्डिकां तन्मयो भवेत् एवं यः पूजयेत् भक्त्या प्रत्यहं परमेश्वरीं भुक्त्वा भोगान् यथा कामं देवी सायुज्यमाप्नुयात् यो न पूजयते नित्यं चण्डिकां भक्तवत्सलां भस्मीकृत्यास्य पुण्यानि निर्दहेत् परमेश्वरीं तस्मात् पूजय भूपाल सर्वलोकमहेश्वरीं यथोक्तेन विधानेन चण्डिकां सुखमाप्स्यसि वैकृतकं रहस्यं सम्पूर्णं जगदम्बिकायै नमः अथ मूर्तिरहस्यम् ॐ ऋषिरुवाच ॐ नन्दा भगवती नाम या भविष्यति नन्दजा स्तुता या पूजिता भक्त्या वशीकुर्यात् जगत्त्रयं कनकोत्तमकान्तिः या सुकान्तिकनकाम्बरा देवी कनकवर्णाभा कनकोत्तमभूषणा कमलाङ्कुशपाशाब्जैरलङ्कृतचतुर्भुजा इन्दिरा कमला लक्ष्मीः सा श्रीरुक्माम्बुजासना या रक्ततन्तिका नाम देवी प्रोक्ता मया नघा तस्याः स्वरूपं वक्ष्यामि शृणु सर्वभयापहम् रक्ताम्बरा रक्तवर्णा रक्तसर्वाङ्गभूषणा रक्तायुधा रक्तनेत्रा रक्तकेशातिभीषणा रक्ततीक्ष्णनखा रक्तदशना रक्तदन्तिका पतिं नारीवानुरक्ता देवी भक्तं भजेज्जनं वसुधैव विशालाशा सुमेरुयुगलस्तनी दीर्घौ लम्बावति स्थूलौ तावतीव मनोहरौ कर्कशावति कान्तौ तौ सर्वानन्दपयोनिधि भक्तान् सम्पाययेत् देवी सर्वकामदुघौस्तनौ खड्गं पात्रं च मुसलं लाङ्गलं च बिभर्दिशा आख्याता रक्तचामुण्डा देवी योगेश्वरीति च अनया व्याप्यमखिलं जगतस्थावरजङ्गमम् इमां यः पूजयेत् भक्त्या सा व्याप्नोति चराचरम् भुक्त्वा भोगान् यथा कामं देवी सायुज्यमाप्नुयात् अधीतेया इमं नित्यं रक्तदन्त्यावपुस्तवम् तं सा परिचरेत् देवी पतिं प्रियमिवाङ्गना शाकम्भरी नीलवर्णा नीलोत्पलविलोचना गम्भीरनाभिस्त्रिवली विभूषिततनोदरी सुकर्कशश्रमोत्तुङ्ग वित्तपीनघनस्तनी मुष्टिं शिलीमुखा पूर्णं कमलं कमलालया पुष्पपल्लवमूलादिफलाढ्यं शाकसञ्चयम् काम्यानन्तरशैर्युक्तं
क्षुत्रिण मृत्युभयापहम् कार्मुकं च स्फुरत्कान्ति बिभ्रति परमेश्वरी शाकम्भरी शताक्षी सा सैव दुर्गा प्रकीर्तिता विशोका दुष्टदमनी शमनी दुरितापहाम् उमा गौरी सती चण्डी कालिका सज पार्वती शाकम्भरीं स्तुवन् ध्यायन् जपन् सम्पूजयन् नमन् अक्षयन्मश्नुते शीघ्र मन्नपानामृतं फलम् भीमापि नीलवर्णा सा द्रष्टा दशनभासुरा विशाललोचना नारी वित्तपीनपयोधरा चन्द्रहासं च डमरुं शिरः पात्रं च बिभ्रति एकवीरा कालरात्रि सैवोक्ता कामदस्तुता तेजोमण्डल दुर्धर्षा भ्रामरी चित्रकान्तिहृद चित्रानुलेपना देवी चित्राभ्रमण भूषिता चित्रभ्रमरूपाणिशा महामारीति गीयते इत्येता मूर्तयो देव्या याः ख्याता वसुधाधिप जगन्मातुश्चण्डिकायाः कीर्तिताः कामधेनवः इदं रहस्यं परमं न वाच्यं कस्यचित् त्वया व्याख्यानं दिव्यमूर्तीनामभीष्टफलदायकम् तस्मात् सर्वप्रयत्नेन देवीं जप निरन्तरं सप्तजन्मार्जितैर्घोरैर्ब्रह्महत्याशमैरपि पाठमात्रेण मन्त्राणां मुच्यते सर्वकिल्बिषैः देव्या ध्यानं मयाख्यातं गुह्यात् गुह्यतरं महत् तस्मात् सर्वप्रयत्नेन सर्वकामफलप्रदम् एतस्यास्त्वं प्रसादेन सर्वमान्यो भविष्यसि सर्वरूपमयी देवी सर्वं देवीमयं जगत् अतोऽहं विश्वरूपां तां नमामि परमेश्वरीं मूर्तिरहस्यं सम्पूर्णम् ॐ श्री जगदम्बिकायै नमः। क्षमा प्रार्थना स्तोत्र। अपराध सहस्राणि क्रियन्ते अहर्निशं मया दासोऽस्मि मां मत्वा क्षमस्व परमेश्वरी आवाहनं न जानामि विसर्जनं पूजां चैव न जानामि क्षम्यतां परमेश्वरी मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरी यत्पूजितं मया देवी परिपूर्णं तदस्तु मे अपराधशतं कृत्वा जगदम्बेति चोच्चरेत् यां गतिं समवाप्नोति न तां ब्रह्मादयः सुराः सापराधोऽस्मि शरणं प्राप्तस्त्वां जगदम्बिके इदानीमनकम्प्योऽहं यथेच्छसि तथा कुरु अज्ञानात् दुस्मृते भ्रान्त्या यन्यूनमधिकं कृतं तत्सर्वं क्षम्यतां देवी प्रसीद परमेश्वरी कामेश्वरी जगन्मातः सच्चिदानन्दविग्रहे गृहाणार्चामि मां प्रीत्या प्रसीद परमेश्वरी गुह्यातिगुह्यगोत्रीत्वं गृहाणास्मत्कृतं जपं सिद्धिर्भवतु मे देवी त्वत्प्रसादान् महेश्वरी सिद्धिर्भवतु मे देवी त्वत्प्रसादात् सुरेश्वरी जगदम्बिकायै नमः। श्रीदुर्गार्पणमस्तु।